नमस्ते विष्णु महोदया। विष्णो रक्षतु मां चराचर गुरुः कृष्णं नमस्याम्यहं कृष्णेनामरशत्रवो विनिहताः कृष्णाय तस्मै नमः कृष्णादेवसमुत्थितं जगदिदं कृष्णस्य दासोऽस्म्यहं कृष्णे भक्तिरचञ्चलास्तु भगवन् हे कृष्ण तुभ्यं नमः प्रपन्न पारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृततुहे नमः वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। सर्वेषां पुनःस्वागतम्। अनन्या सक्ताः कर्मण्यविद्वांसः सक्ता कर्मण्य विद्वा विद्वा वांसः विद्वांसः सत्वा कर्मण्य विद्वांसः सक्ता सत्वा सक्ता कर्मण्य विद्वांसः विद्वांसः सक्ता कर्मण्य विद्वांसः यथा कुर्वन्ति भारत यदा कुर्वन्ति भारत यदा कुर्वन्ति भारत यथा कुर्वन्ति भारत यथा कुर्वन्ति भारत यथा कुर्वन्ति भारत कुर्याद् कुर्याद् द्वाम् कुर्याद् त्वाम् विद्वाम् कुर्याद् त्वाम् कुर्याद् विद्वाम् कुर्याद् विद्वाम् तथा सक्तः तथा सक्तः कुर्यात् विद्वांस तथा सक्तः कुर्वात् विद् कुर्यात् विद्वांस् तथा सक्तः कुर्यात् विद्या विद्वांस तथा तथा सक्तः वन्स् अगेन् कुर्यात् विद्वांस तथा सक्तः सक्तः कुर्यात् विद्वांस् तथा सक्तः कुर्यात् विद्वान् सत् विद्वान् वस्था सक्तः त्वांस् तथा सत्तः वाम सथा सक्तः चिकीर्षुर्लोकसङ्ग्रहम् चिकीर्षुर्लोकसङ्ग्रहम् उत्तमम् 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 वेल अटेम्प्टेड् धन्यवादः। धन्यवादः। जयम् अनुराधा भगिनी। सक्ताः कर्मण्यविद्वांसः सक्ताः कर्मण्यविद्वांसः सक्ताः कर्मण्यविद्वांसः यथा कुर्वन्ति भारत यथा कुर्वन्ति भारत यथा कुर्वन्ति भारत कुर्यात् विद्वांस् तथा सक्तः कुर्याद् विद्वांस् तथा सक्तः कुर्याद् विद्वांस् तथा सक्तः चिकीर्षुर्लोकसङ्ग्रहम् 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 उत्तमं वेरी गुड वेल चैंटेड कविता ए भगिनी। सक्ताः कर्मण्यविद्वांसः यथा कुर्वन्ति भारत सक्ताः कर्मण्यविद्वांसः यथा कुर्वन्ति भारत सताः कर्मण्यविद्वांसः यथा कुर्वन्ति भारत सक्ताः सक्ताः कर्मण्य अस्तु सक्ताः कर्मण्यविद्वांसः
यथा कुर्वन्ति भारत कुर्यात् विद्वांस तथा सक्तः चिकीर्षुर्लोक संग्रहम् कुर्यात् विद्वांस तथा सक्तः चिकीर्षुर्लोक संग्रहम् कुर्यात् विद्वांसस्था सक्तः चिकीर् क्षम्यता महोदय चिकीर्षुर्लोक संग्रहम् कुर्यात् विद्वाम् दीर्घ विद्वांस तथा सक्तः कुर्यात् विद्वांस तथा सक्तः चिकीर्षुर्लोक संग्रहम् चिकीर्षुर्लोक संग्रमम् संग्रहम् चिकीर्षुर्लोक संग्रहम् धन्यवादः धन्यवादः लक्ष्मी बालन भगिनी सक्ताः कर्मण्य विद्वांसः यथा कुर्वन्ति भारत सक्ताः कर्मण्य विद्वांसः यथा कुर्वन्ति भारत सक्ताः कर्मण्य विद्वांसः यथा कुर्वन्ति भारत दिस् इस् सक्ताः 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 चिकीर्षुर्लोक संग्रहम् कुर्यात् विद्वांस तथा सक्तः चिकीर्षु लोक संग्रम संग्रहम कुरिया द्विद्वाम स्तथा सत्तह चिकीषु लोक संग्रम हम कुरिया विद्वाम स्तथा सत्तह विद्वाम स्तथा सत्तह ओके कुरिया द्विद्वाम स्तथा स्तथा सत्तह करेक्ट कुर्यात् विद्वांस तथा सत्तह कुर्यात् द्वित्वाम विद्वाम द्वित्वाम विद्वाम तथा हां द्वित्वाम ना विद्वाम द्विद्वाम ना देन यू शुड टेल कुर्यात् विद्वाम विद्वाम यू आर टेलिंग कुर्यात् विद्वाम देन यू आर ब्रेकिंग इट हियर कुर्यात् विद्वाम अदरवाइज कुर्यात् विद्वांस तथा सत्तह ओके कुर्यात् द्विद्वाम स्तथा सत्तह चिकीषु लोक संग्रहम् यस इट्स अ बिट डिफिकल्ट पादास टू पादास अ बिट डिफिकल्ट सो यू कैन प्रैक्टिस दैट या थैंक यू धन्यवाद रंगनायकी भगिनी यस मैम सक्ताः कर्मण्य विद्वांसः यथा कुर्वन्ति भारत कुर्यात् विद्वांस तथा सक्तः चिकीर्षुर्लोक संग्रहम् सक्ताः कर्मण्य विद्वांसः यथा कुर्वन्ति भारत कुर्यात् विद्वांस तथा सक्तः चिकीर्षुर्लोक संग्रहम् यत् सक्तः नॉट सक्तः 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 ओके shall I repeat? Yes. Sakta karmanya vidvamshaka yata kurvanti bharata kuryat vidvams tata saktaha chiki shurloka sangraham. Dhanyavadaha. Uma bhagini. Sakta karmanya vidvamshaka yata kurvanti bharata कुर्यात् विद्वांस तथा सक्तः चिकीर्षुर्लोक संग्रहम् उमा भगिनी अस्तु जयलक्ष्मी बाब्जी भगिनी जयलक्ष्मी बाब्जी भगिनी
Yes, Bhagini. Yes, Bhagini. Yes, sir. Shall I repeat, sir? Yeah. Yes. Sattah karmanya vidvamsaha yatha kurvanti bharata kuryat vidvamstatha saktah chikirshur loga sangraham. Uttamam. Very uttamam. Good. Well done. Any other? Thank you, sir. Thank you. Lalita Sita Raman Bhagini. Yes, ma'am. Na buddhi bhedam janayed. Na buddhi bhedam janayed. Na buddhi bhedam janayed. Ajnanam karma sanginam. Ajnanam karma sanginam. Ajnanam karma sanginam. Ajnanam. Ajnanam. Ajnanam karma sanginam. Ajnanam karma sanginam. Joshayet sarva karmani. Joshayet sarva karmani. Joshayet sarva karmani. Joshayet sarva karmani. Joshayet, okay. Joshayet sarva karmani. Joshayet sarva karmani. Vidvan yuktas samacharan. Vidvan yuktas samacharan. Vidvan yuktas samacharan. Dhanyavad. Well chanted. Thank you. Ratnamala Bhagini. Na buddhi bhedam janayet. Na buddhi bhedam janayet. Na buddhi bhedam janayet. Ajnanam karma sanginam. Ajnanam karma sanginam. Ajnanam karma sanginam. Joshayet sarva karmani. Joshayet sarva karmani. Joshayet sarva karmani. Vidvan yuktas samacharan. Vidvan yuktas samacharan. Vidvan yuktas samacharan. Dhanyavadaha. Well chanted. Shaila Harish Bhagini. Na buddhi bhedam janayet ajnanam karma sanginam. Shailaja Bhagini. Shailaja Bhagini. Uma Raghavendra Rao Bhagini. Nabuddhibhedam janaye. Nabuddhibhedam janaye. Ajnanam karma sanginam. Ajnanam karma sanginam. Ajnanam karma sanginam. Joshayet sarva karmani. Joshayet sarva karmani. Joshayet sarva karmani. Vidvan yuktas samacharan. Vidvan yuktas samacharan. Vidvan yuktas samacharan. Dhanyavadaha. Well chanted. Vasanti Bhagini. Na buddhi bhedam janayet ajnanam karma sanginam. Vasanti Bhagini. Na buddhi bhedam janayet ajnanam karma sanginam. Na buddhi bhedam janayet ajnanam karma sanginam. Joshayet sarva karmani vidvan yuktas samacharan. Joshayet sarva karmani vidvan yuktas samacharan. Joshayet sarva karmani vidyanyuktas samacharan. Joshayet sarva karmani. That is a hraswa here. So you have to stop there. And vidvan yuktas samacharan. Joshayet sarva karmani. Vidvan yukta joshayet sarva karmani.
विद्वान युक्त समाचरण विद्वान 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 युक्त समाचरण विद्वान युक्त समाचरण विद्यानुक्त समाचरण धन्यवाद धन्यवाद न बुद्धि भेदं जनयेत् अज्ञानं कर्म संगिनां जोषयेत् सर्वकर्माणि विद्वान्युक्तः समाचरन् न बुद्धि भेदं जनयेत् अज्ञानं कर्म संगिनां जोषयेत् सर्वकर्माणि विद्वान्युक्तः समाचरन् धन्यवादः वेल चैंटेड ओनली थिंग इज हियर इट शुड बी It more raswa, it not be prolonged. Is it because Joshaye sarva karmani. Yes. Vidvan yuktas. Vidvan yuktas samacharan. Thank you. Okay. Okay, thank Astu you. Ar Vijay Lakshmi Bhagini. Astu Bhagini. Bhukti bhedam janayet ajnanam karma sanginam Joshaye sarva karmani Vidvan yuktas समाचरन् न बुद्धि भेदं जनयेत् अज्ञानं कर्म संगिनां जोषयेत् सर्वकर्माणि विद्वान्युक्तः समाचरन् धन्यवादः वेल चैंटेड धन्यवादः आर लक्ष्मी भगिनी प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहमिति मन्यते धन्यवाद वेल चैंटेड वनजा भगिनी प्रकृतेः क्रियमाणानि वनजा भगिनी यस मैम प्रकृतेः क्रियमाणानि गुणै कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहमिति मन्यते प्रकृते महोदय आई प्लीज रिपीट आई फॉलो प्रकृतेः क्रियमाणानि प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहमिति मन्यते
कर्ता हमीदि मन्यते धन्यवाद यू कैन कंसंट्रेट ऑन दिस ह्रस्व दीर्घ इट बी दिस ऑल ह्रस्व सो कर्ता हमीदि मन्यते कर्ता हमीदि मन्यते please listen to this you can listen to this and see how it is pronounced okay धन्यवाद thank you जंकना भगिनी सत्येह क्रियमानानि गुणैः कर्माणि सर्वशः प्रकृतेः क्रियमानानि गुणैः कर्माणि सर्वशः प्रकृतेः क्रियमानानि गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहमिति मन्यते अहंकार विमूढात्मा कर्ताहमिति मन्यते अहंकार विमूढात्मा कर्ताहमिति मन्यते धन्यवाद धन्यवाद पद्मसानी भगिनी प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहमिति मन्यते प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहमिति मन्यते धन्यवाद राधा एस के भगिनी प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहमिति मन्यते प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहमिति मन्यते धन्यवादः वेल चैंटेड नागपद्मजा भगिनी तत्त्वविद्धो महाबाहो तत्त्वविद्धो महाबाहो तत्त्वविद्धो महाबाहो तत्त्वविद्धो महाबाहो गुणकर्म विभागयोः गुणकर्म विभागयोः गुणकर्म विभागयोः गुणागुणेषु वर्तन्ते गुणागुणेषु वर्तन्ते गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते इति मत्वा न सज्जते इति मत्वा न सज्जते धन्यवादः वेल चैंटेड वेल चैंटेड सुभाषिनी भगिनी तत्त्ववित्तु महाबाहो तत्त्ववित्तु महाबाहो तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणकर्म विभागयोः गुणकर्म विभागयोः गुणागुणेषु वर्तन्ते गुणागुणेषु वर्तन्ते गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते इति मत्वा न सज्जते इति मत्वा न सज्जते धन्यवादः वेल चैंटेड कोमला रघुनाथ भगिनी तत्त्ववित्तो महाबाहो गुणकर्म विभागयोः तत्त्ववित्तो महाबाहो गुणकर्म विभागयोः तत्त्ववित्तो महाबाहो महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते धन्यवादः वेल चैंटेड वेल चैंटेड राधिका कुमारा भगिनी तत्त्ववित्तो महाबाहो गुणकर्म विभागयोः तत्त्ववित्तो
तु महाबाहो गुणाकर्म विभागयोः तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते धन्यवादः वेल चैंटेड भुवनेश्वरी भगिनी तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणकर्म विभागयोः गुणकर्म विभागयोः गुणकर्म विभागयोः गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते धन्यवादः वेल चैंटेड अनुराधा यस भगिनी तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते तत्त्ववित्तु महाबाहो गुणकर्म विभागयो गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते धन्यवादः वेल चैंटेड वेल चैंटेड गीता एनएस भगिनी तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते विभागयोः महाप्राण विभागयोः गुणकर्म विभागयोः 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 वी कैन प्रैक्टिस दैट विभागयोः विभागयोः ओके प्रैक्टिस दैट धन्यवादः वन मोर पर्सन मधुसूदन राव महोदय तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते धन्यवादः वेल चैंटेड वेल चैंटेड थैंक यू सर पद्मा वेंकटेश्वरन भगिनी तत्त्ववित्तु तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते धन्यवादः वेल चैंटेड थैंक यू चांदि फोर श्लोकास सत्ताः कर्मण्य विद्वांसः यथा कुर्वन्ति भारत कुर्यात् विद्वांस तथा सक्तः चिकीर्षुर्लोक संग्रहम् न बुद्धिभेदं जनयेत् अज्ञानां कर्म संगिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः
गुणा गुणेषु वर्तन्ते इति मत्वा न सज्जते। समापयामः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांतिः। धन्यवादः। पुनर्मिलामः। धन्यवादः महोदय। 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 समापयामः महोदय। समापयामः। धन्यवादः।